ओम श्री परमात्मने नमः। गीताभ्यासे 12-3 ये त्वक्षरमनिर्देश्यम प्लस 12-4 संनियम्येन्द्रियग्रामम। ये त्वक्षरमनिर्देश्यम अव्यक्तं पर्युपासते ये तु अक्षरम अनिर्देश्यम अव्यक्तं पर्युपासते। सर्वत्र गमचिन्त्यं च कूटस्थमचलं ध्रुवम्। सर्वत्र गम अचिन्त्यं च कूटस्थम अचलं ध्रुवम्। संनियम्येन्द्रियग्रामं सर्वत्र समबुद्धयः। संनियम्य इन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः। ते प्राप्नुवन्ति माम् एव सर्वभूतहिते रताः। वाक्यांशशः विश्लेषण। अनुक्रमाङ्कः कर्तृपदीयाः कर्मपदीयाः अन्ये सुबन्तः विधेयाः अव्ययान् कृदन्ताः तिङन्ताः। ये तु इन्द्रियग्रामं संनियम्य समबुद्धयः सर्वत्र अक्षरम् अनिर्देश्यम् अव्यक्तं सर्वत्रगम् अचिन्त्यं च कूटस्थम् अचलं ध्रुवं पर्युपासते। वाक्यांशः 1A to 1D make a subclause. The words sarvatra samabuddhaya in 1C make a phrase because they are closely related to each other. The word dhruvam can be parsed either as an adjective along with the other adjectives aksharam, anirdeshyam, avyaktam, sarvatragam, achintyam, kutashtam, achalam, or as an adverb vidheya dhruvam paryupasate with determination dhruvam. ते सर्वभूतहितैरताः माम् एव प्राप्नुवन्ति. वाक्यांशः 1A and 1F make the main clause. The phrase sarvabhutahite rataha is adjectival of te, though the word sarvabhutahite is related only with rataha. So sarvabhute, either we have to take sarvabhute rataha te prapnuvanti, mam eva prapnuvanti. The word mam is object of only prapnuvanti. So rataha, the krudantam, doesn't have an object. अन्वयशः शब्दाभ्यासः। ये तु ये यत् सर्वनाम अत्र पुल्लिंगम प्रथमा बहुवचनम तु हाउएवर अव्ययम। इंद्रियग्रामं संनियम्य इंद्रियग्रामं इंद्रियग्राम पुल्लिंगम द्वितीया एकवचनम। इंद्रियाणां ग्रामः इंद्रियग्रामः षष्ठी तत्पुरुषः। इंद्रियाणां इंद्रिय ऑर्गन नपुंसकलिंगम षष्ठी बहुवचनम। ग्रामः टाउन community, the ensemble पुल्लिंगम प्रथमा एकवचनम। संनियम्य संनियम सम प्लस नी प्लस यम धातोः ल्यबन्तम। संनियम to keep under total control सम। सर्वत्र समबुद्धयः सर्वत्र at all instances, not just at all places, at all instances अव्ययम। समबुद्धयः समबुद्धि विशेषणम् अत्र पुल्लिंगम प्रथमा बहुवचनम। समाबुद्धि यस्य सः समबुद्धि बहुव्रीहि। समा सम इवन विशेषणम् अत्र स्त्रीलिंगम प्रथमा एकवचनम। बुद्धि बुद्धि इंटेलेक्ट स्त्रीलिंगम प्रथमा एकवचनम। अक्षरम अनिर्देश्यम अव्यक्तं सर्वत्रगम अचिन्त्यं च कूटस्थम अचलं ध्रुवं पर्युपासते। अक्षरम अक्षर विशेषणम् अत्र पुल्लिंगम नपुंसकलिंगम वा द्वितीया एकवचनम। न क्षरः यस्य सः तत् वा अक्षरः अक्षरं वा न बहुव्रीहि। क्षरः क्षर एडजेक्टिव क्षरति स्यन्दते मुञ्चति वा। क्षर अच मेल्टिंग अवे मूवेबल पेरिशेबल
अनिर्देश्यम् अनिर्देश्य विशेषणम् अत्र पुल्लिंगं नपुंसकलिंगं वा द्वितीया एकवचनं न निर्देश्यः और न निर्देश्यम् इति अनिर्देश्यः अनिर्देश्यं वा न तत्पुरुषः निर्देश्यः निर्दिश धातोः ण्यत् विशेषणं निर्देश्य निर्दिश षष्ठगणीयः परस्मैपदी टू पॉइंट आउट इंडिकेट शो एकैकं निर्दिशन् अंगुल्या निर्देशति टू साइन हियर डिस्क्राइब that is a better meaning anirdeshya not describable अव्यक्तम अव्यक्त विशेषणम् अत्र पुल्लिंगं नपुंसकलिंगं वा द्वितीया एकवचनं न व्यक्तः व्यक्तं वा न तत्पुरुषः व्यक्त व्यंज वि अंज धातोः क्त विशेषणं व्यक्त व्यंज सप्तमगणीयः परस्मैपदी टू रिवील मैनिफेस्ट शो to become to indicate to denote vyakta past participle manifested displayed developed created so vyakto vyakte तरश्चावसि प्राकाम्यम ते विभूतिषु evident manifest clear सर्वत्रगम सर्वत्र ग विशेषणम् अत्र पुल्लिंगं नपुंसकलिंगं वा द्वितीया एकवचनं सर्वत्र गच्छति इति सर्वत्र ग उपपत् तत्पुरुष अचिन्त्यम् अचिन्त्य विशेषणम् अत्र पुल्लिंगं नपुंसकलिंगं वा द्वितीया एकवचनं न चिन्त्यः चिन्त्यं वा न तत्पुरुषः चिन्त्य चिन्त धातोः ण्यत् विशेषणं चिन्त्य चिन्त चितिं स्मृत्यां to contemplate, to think, to discuss, to remember, to worry, चुरादि दशमगणीयः उभयपदी सकर्मकः set. Achintyam, you just cannot think what it is. Ch avyayam and कूटस्थम कूटस्थ विशेषणम् अत्र पुल्लिंगं नपुंसकलिंगं वा द्वितीया एकवचनं कूट एडजेक्टिव false as in kutaः स्युः पूर्वसाक्षिणः दुस्तोष कूटयोगिनां. This is from Bhagavatam. Immovable, steady, despised, rather puzzling question, naughty or intricate point. So kutastha. Achalam अचल विशेषणम् अत्र पुल्लिंगं नपुंसकलिंगं वा द्वितीया एकवचनं न चलः चलं वा न तत्पुरुषः चल एडजेक्टिव चल अच मूविंग ट्रेम्बलिंग शेकिंग अचल स्टेडी कांस्टेंट नॉट मूविंग इमूवेबल ध्रुवम ध्रुव विशेषणम् अत्र पुल्लिंगं नपुंसकलिंगं वा द्वितीया एकवचनं ध्रुव एडजेक्टिव फिक्सेड फर्म immovable, stable, permanent, constant, unchangeable. इति ध्रुवेच्छामनुशासति सुताम्. ज्ञातस्य हि ध्रुव मृत्युर्ध्रुवं जन्म मृतस्य च. This is from Bhagavad Gita only, 2-27. पर्युपासते पर्युपास परि प्लस उप प्लस आस धातोः लटि प्रथम पुरुषः बहुवचनं पर्युपास टू वर्शिप to do upasana comprehensively pari te tat sarvanama अत्र पुल्लिंगं प्रथमा बहुवचनं सर्वभूत हिते रताः सर्वभूत हित नपुंसकलिंगं सप्तमी एकवचनं सर्वेषां भूतानां हितं सर्वभूत हितं हित धा धातोः हि धातोः वा क्त विशेषणं हित धा दुधाय धारण पोषणयोः to wear, to obey, to wear, to don, to wear, to bear, to support, to nourish, to protect. जुहोत्यादि तृतीयगणीयः उभयपदी सकर्मकः अनिल. He
गतौ वृद्धौ च, टू गो, टू ग्रो, स्वादि पंचमगणीयः परस्मैपदी सकर्मकः अनिट्, हित धाक्त हिक्त वा, put, laid, placed, held, taken. I think the better meaning I have underlined, highlighted. Yeah. Well-being, welfare, good. Sarvesham bhutanam, of all creation. Sarvabhute hiteratah, who are engaged in the welfare of every creation, all creation. रताः, रम धातोः क्तविशेषणं रत, अत्र पुल्लिङ्गं प्रथमाबहुवचनं, रम रमं क्रीडायां, टू एन्जॉय, टू रिजॉइस, टू प्ले, भ्वादिः प्रथमगणीयः आत्मनेपदी अकर्मकः अनिट्, माम एव प्राप्नुवन्ति, माम अस्मत् सर्वनाम द्वितीया एकवचनम्, एव ओन्ली अव्ययम्, प्राप्नुवन्ति, प्राप् धातोः लटि प्रथमपुरुषः बहुवचनं, प्राप् पंचमगणीयः परस्मैपदी, टू गेट, ऑब्टेन, गेन, एक्वायर, अतिथिं नाम काकुत्स्थात् पुत्रं प्राप कुमुद्वती, दिस फ्रॉम रघुवंशम, टू अटेन, टू गो टू रीच अप टू, अन्वयार्थ, ओवरऑल मीनिंग, ये तु दोज हु इंद्रियग्रामं संयम्य, having subdued all the senses, सर्वत्र समबुद्धयः, being even minded, अक्षरम अनिर्देश्यम अव्यक्तम सर्वत्रगम अचिंत्यम च कूटस्थम अचलम ध्रुवम पर्युपासते, वर्शिप मी एज द अक्षरम इंडिस्ट्रक्टिबल, अनिर्देश्यम अनडिफाइनेबल, अव्यक्तम नॉट मैनिफेस्ट, सर्वत्रगम omnipresent, अचिंत्यम unthinkable, कूटस्थम द primeval, achalam the immutable, dhruvam the eternal. They sarvabhute hite ratah, engage in the welfare of all beings. Mam eva prapnuvanti, come to me only. Chanda Vishleshan. Ye tvaksharam adirdeshya अष्टाक्षराणि मनिर्दे, एतेषां मात्राः एका द्वे द्वे, मव्यक्तं पर्युपासते अष्टाक्षराणि र्युपास, एतेषां मात्राः एका द्वे एका, सर्वत्र गमचिन्त्यं च अष्टाक्षराणि मचिन्त्यं च, एतेषां मात्राः एका द्वे द्वे, कूटस्थमचलं ध्रुवम् अष्टाक्षराणि चलं ध्रु, एतेषां मात्राः एका द्वे एका, अस्मिन् द्वादशाध्याये तृतीये श्लोके अनुष्टुप् छन्दः, संयम्येन्द्रियग्रामम् अष्टाक्षराणि इन्द्रियग्रा, एतेषां मात्राः एका द्वे द्वे, सर्वत्र समबुद्धयः अष्टाक्षराणि मबुद्ध, एतेषां मात्राः एका द्वे एका, ते प्राप्नुवन्ति मामेव अष्टाक्षराणि इति मामे, एतेषां मात्राः एका द्वे द्वे, सर्वभूतहिते रताः अष्टाक्षराणि हितेर, एतेषां मात्राः एका द्वे एका, अस्मिन् द्वादशाध्याये चतुर्थे श्लोके अनुष्टुप् छन्दः। स्वाध्यायः, notes of self study. In his question, Arjuna had mentioned two categories, Tvam Paryupasate and Aksharam Avyaktam Paryupasate. The mention Mayi Manaha Aveshya in 12-2 was answered with reference to the category 1, Tvam Paryupasate. Here, the answer is with reference to category 2, that is Yetu Aksharam Avyaktam Paryupasate, with many more adjectives added, Anirdesham, Sarvatragam, Achintyam cha, Kutastham, Achalam, Dhruvam. In Shabdabhyasaha, I thought it good to analyze the grammar of all these as Pullingam Napusakalingam va, Dvitiya Ekvachanam, masculine or neuter. Sri Krishna has been advocating that he is to be understood by what principle, Tattvam, neuter, he stands for, not just as the person, Sri Krishna, masculine. See, Natumabhijananti, Tattvena taschyavanti te, 9-24. They do not recognize me Tattvena in my true nature, hence they fall back into this mortal world. The category 2
appears to be yet different from Yepyanya Devata Bhakta Yajante 9-23. Those who are devoted to Anya Devata, other divinities. This category too seems to be akin to the Islamic practice, which regards no Devata, deity. But there is a lot of immaturity because the Muslims do not tolerate any affront of the Prophet. Is the Prophet Devata for them? Immaturity. This category too, that is Yetu Aksharam Avyaktam Puribhasate, appeals to be of much higher intellectual caliber. In 7-16, four types of bhaktaha are mentioned. Chaturvidha bhajante mam janas sukritinor arto jidnyasur artharthi jnani cha bharatarshabha. Artaha jidnyasu artharthi jnani. Sukritina, the righteous one, who worship me, mam bhajante, are of four types, chaturvidha. They who suffer, arta. B, they who are curious, jidnyasu. C, they who thirst after truth, artharthi, or those who aspire for some gain, arth. Artha, gain, and arthi, aspiring. D, they who are wise, jnani, who know, jnani, who are intelligent, jnani. Actually, the four types seem to be types of how people get initiated into being his bhakta. For example, those who suffer, when they find that no remedy by any doctor or whatever cures their malady, then they think better to submit to the Almighty. So become his bhakta. So, how people get initiated into being his bhakta. Those who are curious. So because of curiosity, they get initiated. Those who thirst after truth, or those who aspire for some gain. Like there are students who think of paying their obeisances to the deity when it is examination time. So let me pass my examination, then by that itself they are bhakta, aspiring for some gain. And they who are wise, jnani. The category jnani seems to be same as this category too, that is yetu aksharam avyaktam paribhasate. We should be happy first and foremost to be a bhakta. That is the basic thing. Shubhamastu.